सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात्, सज्जन शान्तिमाप्नुयात्, शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं, सर्वाणि भूतानि भजन्तु शान्तिं, सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वस्तरतु दुर्गाणि, सर्वो भद्राणि पश्यतु, सर्वसद्बुद्धिमाप्नोतु, सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात्, सज्जन शान्तिमाप्नुयात्, शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं, सर्वाणि भूतानि भजन्तु शान्तिं, सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वस्तरतु दुर्गाणि, सर्वो भद्राणि पश्यतु, सर्वसद्बुद्धिमाप्नोतु, सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात्, सज्जन शान्तिमाप्नुयात्, शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं, सर्वाणि भूतानि भजन्तु शान्तिं, सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वस्तरतु दुर्गाणि, सर्वो भद्राणि पश्यतु, सर्वसद्बुद्धिमाप्नोतु, सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात्,
सज्जनः शान्तिमाप्नुयात् शान्तो मुचितबन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम् ॐ शान्ति शान्ति शान्तिः ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ दुर्जनः सज्जनो भूयात् सज्जनः शान्तिमाप्नुयात् शान्तो मुचितबन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम् ॐ शान्ति शान्ति शान्तिः ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ दुर्जनः सज्जनो भूयात् सज्जनः शान्तिमाप्नुयात् शान्तो मुचितबन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम् ॐ शान्ति शान्ति शान्तिः ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ दुर्जनः सज्जनो भूयात् सज्जनः शान्तिमाप्नुयात् शान्तो मुचितबन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः
सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्नुयात् शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्नुयात् शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्नुयात् शान्तो मुचित बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत्। ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम्। ॐ शान्ति शान्ति शान्तिः। सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु।
सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्नुयात् शान्तो मुचेत बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि भूतानि भजन्तु शान्तिं सर्वाणि भूतान्यपि नारायणः सम्पूर्णमानन्दमुपाश्रयन्ताम् ॐ शान्ति शान्ति शान्तिः सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वसद्बुद्धिमाप्नोतु सर्वत्र नन्दतु ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्नुयात् शान्तो मुचेत बन्दिभ्यो मुक्ताश्चान्यान् विमोचयेत् ॐ सर्वाणि भूतानि विशन्तु सौख्यं सर्वाणि